ूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविधा नेता प्रधानपुरुषेश्वरः नारसिंहव केशवः पुरुषोत्तमः षटव शर्वशिवस्थानुर्भूतादर्मि सम्भवो भावनो भरता प्रभवप्रभुरीश्वरः स्वयम्भूषम्पुरादित्यः पुष्कराक्ष्णोमः स्वनः अनाधिधनुपदुत्तमः अप्रमेयो हृषि केशः पद्मना प्रभुः ष्टस्तविग्राह्य शाश्वतः कृष्णोर्लोहिताक्षप्रदर्दनः प्रभूतस्त्रिक्रुद्धा वा पवित्रम् मङ्गलम् पदम् ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठः प्रजापतिः हिरण्यगरभो भूगरभो माधवो मधुसूदनः केश्वरो विक्रमी दिल्वी मेधावी विक्रम क्रम अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान सुरेश शरण शर्म विश्वरेता संवत्सरो व्याल प्रत्यय सर्वदर्शन अजस्वेश्वर सिद्ध सिद्धि सर्वाधिच्युता

सरवः सरव विश्वमिर विश्वक्सेन उदनादनह वेदो वेदविदु व्यंगो भेरांगो वेदवि कवि लोकाध्यक्ष सुराध्यक्षो धर्म अध्यक्ष कृता चतुरात्मा ततर्यो ह चतुरत्रम श्रश्चतुरभुज विराजेश्वरुवोजनं देवयो निः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघश्रुतिरुत्तः अतीन्द्रः संग्रहः सर्वो धृतात्मा नियमोयमहं वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महा महावीर रम महा वीरयो महा शक्ति महा कृति अनिरोदय शव पुश्री मानेयात्मा मही भर्ता श्री निवास सता अनिरुद्ध सदानंदो गोविंदो गोविंदा पतिह मरि चरद मनोहं सस परनम बुद्ध गौतमह पद्मनाभ प्रजापतिह

युगा दृद्युगा कमा इष्टो वशिष्ठ व्यक्तूप्रजितनजितुष्टो वशिष्टशिष्टे शिखंडीन हूशोज क्रोध क्रोधकृ करताबाही अच्त प्रतिण प्राणदोवासवाज अधिष्ठाम प्रतिष्ठि स्कन्द स्कन्दस्कन्दधरो धृ वरदो वायुवाहनः वायुवासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारशुरशोरजनेश्वरः अनुकूलश्शतावर्तः पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगरभः शरीरभृत महद्विरुद्धो वृद्धात्मा गरुडध्वजः अतुलशरभो भीमः समयग्नो हरिरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान्धमिरिन्दयः विक्षरो रोहितो मार्भो हेतुर्सह महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देव श्रीकरवः परमेश्वरः करणं कारणं करता विकरतागहनूगः व्यवसायोव्यवस्थानसंस्थानस्थानदो ध्रुवः पररजः परमस्पष्टस्तुष्टस्पुष्टशुभे क्षणः रामो विरामो विरजो मार्गो नियो नयो नयः वीरशक्तिमता श्रेष्ठो धर्मो धर्मभिरुत्तमः वैकुण्ठः प्रणवः पृथुः हिरण्यकरभः शत्रुघ्नो व्याप्तो वायुरथोऽक्षदः ऋतुः सुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणम् बीदं व्ययम् अरथोऽनर्थो महाघोशो महाभोगो महाधनः अनर्विण्णस्तो भूधर्मयोगो महामघः

वत्सरो वत्सरो वत्सी रत्नगर भूधनीश्वर धर्म कृत धर्म कृत धर्मी सदशक्षरम अक्षरम अभिज्ञाता सहस्रां सुरविधाताकृतलक्षण बभस्ती सत्वस्तो भूत महेश्वर देवेशो देवगुरु उत्तरो गोपतरगोप्ताज्ञानगम्यः पुरातनः शरीरीभूतभृद्धोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुदिपुरुसत्तमः विनयोदयः सत्यसन्दोदाचारः सात्वम्पतिः दीपो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिषयोऽन्तकः अजो महाधस्वाभाव्योत्तामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षः कपिलाचार्यः कृतज्ञो मेधिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृम्भः कृतान्तकृत महापराहो गोविन्द शुषेणः कनकाङ्गदीः गुह्यो गभीरो गहनो स्वाङ्गोदितः कृष्णो वर्णो वर्णो रक्षः पुष्कराक्षो महामना भगवान् भगानन्दी वनमले आदित्यो ज्योतिरादित्य सहिष्ठुरगतिसत्तमः सुधन्वाः खण्डपरशरदारुणो द्रविणः प्रथ दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिदः त्रिसामासामकृत्सामनिर्वणम्भेषदम्भिषक संन्यासकृत्तमः शान्तो निष्ठा शान्तः परायणं शुभाङ्गः शान्तिदस्रष्टाकुमुदः कुबलेशयः गोहितो गोपतरगोप्ता वृषभाक्षो वृषप्रियः हरिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमकृत् शिवः श्रीवत्सवस्स श्रीवास श्रीपदि श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः सख्य संगशरानंदो नंदर ज्योतर गणेशवर विजितात्म विधेयात्मा सक्कीर्तिश्चिन्न संशय उदीर्ण सर्वदश्चक्षुर नीशश शाश्वत स्थिरः भूषयो भूषणो भूतर विशोक शोकनाशनः अर्थिसमानरदित पुंभो विशुद्धात्मा विशोधना अनिरर्थो प्रतिरक प्रद्युग्नो विदितक्रवा मिनिः वीरशोरिशोरिधनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपरः कामीकातकृतागमः अनिरदेशवस्मरवीरोऽनन्तो नन्दयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्दनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रम महाक्र महान तेज महोरग महा क्रतर महाय्स्वहाय महाव प्रियस्त्रो प्रिय पूर्ण पूरयता पुण्यपुण्यकीर्तिरना मनोजवस्तीक वसुरेता वसु प्रद वसु प्रदो वासुदेव वसुर वसु, वसु मनाह भूतः सत्परायणः सूरते नो य श्रेष्ठस्वन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो धृप्तो पराजितः विश्वमुत्तरमहामूतरदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्तशतमूर्तिश्शताननः एको नैकस्स वाक् किं यत्तत्पदमनुत्तमं लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हे माङ्गोवराङ्गन्दनाङ्गति वीरः विषमशून्यो धृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकघृक सुमेरमेधयो सत्यमेधा तेजोरबर प्रग्रहो निग्रह चतर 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 व्योकृगृद चतरमूर्ति्यूहच चतति चतरात्मा चतुर्भाव चतुर्वेद विवेकपात सवरतात्मादुराक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो द शुभाङ्गो लोकचारङ्गस्तुतं तु वरधनः इन्द्रकर्मामहा कर्म कृतकर्म कृतागमः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को सर्ववागीश्वरेश्वरः महाह्रदो महागरुतो महाभूतो महा महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निलः अमृतांशोऽमृतवस्सर्वग्नः सर्वगोमुखः सुलभस्वरतः सिद्धशत्रुदिश्रतापनः निग्रोधो दुम्बरोष्वष्टश्चाणोरात्र सहस्रात्सप्तदिह्वः सप्तैर्धाः सप्तवाहनः अमृतरागो चिंतो भयक्रत भयनाशना हान अनरे प्राहत्कर्षतुलो ग्रन्वल नरग्रनोमहान अजत्स्वत्तस्वास्य प्रागुम श्रोबम योगी योगी रस्सरे वकामदाह आश्रम आश्रमनक्षाम सुबरनोवा युवाहना हान दंडो दमिता

अनन्तरूपोऽन्तश्रीर्जितमन्यश्रोगभीरात्मा विदिशो व्यादिशोदिशः अनादरभूर्भुवो लक्ष्मी सुवीरोचिराङ्गतः जननोदन जन्मादर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रचागरः ऊर्स्वगः सत्पदाचारः प्राणदःपणवष्पणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः

शङ्खभृन्दकी चक्रीशाङ्गभृन्वा गदाधरः रथाङ्गणिरक्षोहरणायुधः सर्वप्रहरणायुध ॐ न इति वनमालिगधीशाङ्गी शङ्के चक्री च नन्दकी श्रीमान्नारायणो विष्णुवासुदेवोऽभिरक्षतो वनमालिगधीशाङ्गी शङ्के श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीरामनामवरान ॐ नम इति अच्युतानन्तगोविन्दनामोच्चारणभेषजा नश्यन्ति सकलारोगात् सत्यं सत्यं वराम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युतानन्त गोविन्दस्मृतिमात्राभिनाशनात् लोकान्मे नाशय शेषानाशन्वन्तरे हरे परवादेवादि निकाय श्री राम दय राम दय दय राम राम श्री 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 दय राम दय दय राम राम श्रीराम दय रामदय जय राम राम श्रीराम जय राम जय जय राम राम श्रीराम जय राम जय जय राम राम श्रीरामदय राम दय दय राम राम जय राम दय दय राम राम जय राम जय जय राम राम श्रीराम रा दय राम जय जय राम राम श्रीराम रा दय जय राम रामं दुर्वारदेवालिनिकायकालं संसारसिन्धोरपरञ्चकूलं कृष्णावृतत्ताक्षयसिधुकूलं भवार्णवस्योत्तरणानुकूलम् मालनीलं कृत हेममालं विश्वस्य मूलं विविधोरुलीलं भैष्मीविरोलं भुवने कपालं भक्तालबालं प्रणमामि बालम् उलूखलं धामवरेण बध्वा कर्षन् भवान् भूमिरहोऽन्यपातयत् यभज्यपादयत् कलिं खलं हरे विभिन्द्य विद्याद्वयमद्य सद्यः अपारे क्षीरोधेतनसंसारिरधुधा हररणैवागृह्णाचुरजमतितां किं तथुगवां भगवतः पश्यत कृपां नमामि कृष्णं प्रविलुप्तकृष्णं स्मरामि बालं मनसा सुलं भजामि देवं दरितो गदावं दयाभिमं दयितं निपां पञ्चमे स्वीयवर्याय कृष्णसेवा महोत्सवे विश्वेशतीर्थयतिना पद्यपञ्चकम् तपस्वाध्यायशुश्रूषा कृष्णपूदारतं मुनिं विश्वेशमिष्टदं वन्दे परिराट्चक्रवर्तिनिम् श्रीकृष्णार्पणमस्तु